श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिरूपणम्। नैयायिकाः वाक्ये शक्तिं न अङ्गीकुर्वन्ति। तर्हि अनेन किं ज्ञायते? अस्माकं मते वाक्यस्फोटः इति उक्तं किल। वाक्यस्फोटपक्षे सम्पूर्णस्य वाक्यस्य एकः अर्थः। यथा वा अहम् इतः पूर्वमपि उक्तवान्, शार्ट् हैण्ड् विद्यते किल, शार्ट् हैण्ड् इति वदन्ति किल। तत्र सम्पूर्णस्य वाक्यस्य स्थाने एकां रेखां लिखन्ति। इत्युक्ते तस्मिन् वाक्ये बहूनि पदानि भवेयुः, एकैकस्यापि पदस्य एकः अर्थः। सर्वेषाम् अर्थानां मेलनेन वाक्यस्य एकः अर्थः। तम् अर्थं बोधयितुम् एका रेखा। तद्वत् इति चिन्तये, तथा विद्यते इति अहं चिन्तये। तद्वत् वाक्यं विद्यते किल, वाक्यस्य एकः अर्थः। सः वैयाकरणानां मते वाक्यस्फोटः इति उक्तम्। इति उक्तं। एवञ्च इतः पूर्वमपि किमुक्तं, पदम् इति पृथक् विद्यते, पदात् एकः अर्थः बोध्यते। तदनन्तरं तावत् एतेषां सर्वेषामपि अर्थानां मेलनेन वाक्यार्थः भवति। तर्हि अयम् एकः पक्षः। तर्हि वाक्यार्थः विद्यते किल, वाक्यार्थबोधनाय वाक्यस्य शक्तिः विद्यते इति न। वाक्यस्य शक्तिः एव नास्ति। वाक्ये पदानि सन्ति, सर्वेषामपि पदानां पृथक् पृथक् शक्तिः विद्यते। एवञ्च एकैकं पदं स्वनिष्ठशक्त्या एकैकम् अर्थं बोधयन्ति। तदनन्तरं यः श्रोता विद्यते तस्य मनसि सर्वेषाम् अपि अर्थानाम् एकीकरणं भवति। तद् एवं रीत्या भवति बोधः इति केचन वदन्ति। तदेव अभिहित अन्वयवादः। अतः वाक्यस्य शक्तिः नास्ति इति वदन्ति। कस्य मतम् इत्युक्ते नैयायिकानां। वैयाकरणानां तावत् तत्र आरम्भकाले वस्तुतः पदस्य शक्तिः विद्यते, पदस्य पदार्थे शक्तिः विद्यते। वस्तुतः इति पश्यामः, एतत् सर्वं काल्पनिकम् इति वदन्ति। अखण्डं वाक्यम्, अखण्डात् वाक्यात् वाक्यार्थज्ञानं, तावदेव। देवदत्तः ग्रामं गच्छति इति एकं वाक्यं। देवदत्तः इति पृथक् पदं नास्ति, ग्रामम् इति पृथक् पदं नास्ति, गच्छति इति पृथक् पदं नास्ति। देवदत्तः ग्रामं देवदत्तो ग्रामं गच्छति इति भेदं विना देवदत्तः इति पर्यन्तम् एकः भागः, ग्रामम् इति एकः भागः, गच्छति इति एकः भागः इति एव नास्ति। देवदत्तो ग्रामं गच्छति, तस्य कः अर्थः? देवदत्तकर्तृकं ग्रामकर्मकम् उत्तरदेशसंयोगानुरूपं गमनम्, अनुकूलः व्यापारः इत्येवम् अर्थः। एतदेव वैयाकरणानामपि वाक्यस्य वाक्यार्थे शक्तिः, पदस्य पदार्थे शक्तिः तावत्, अथवा प्रकृतेः प्रकृत्यर्थे प्रत्ययस्य प्रत्ययार्थे शक्तिः तावत् कल्पनया स्वीक्रियते। एवम् एते किं वदन्ति नैयायिकाः? विरुद्धतया पदानां स्वस्वपदार्थे शक्तिः विद्यते, तदेव वास्तविकं। वाक्यस्य वाक्यार्थे शक्तिः इति पृथक् किमपि न इति वदन्ति। अवगतं वा? नैयायिकाः वाक्ये शक्तिं न अङ्गीकुर्वन्ति। तथा हि शक्तं पदं, शक्तिविशिष्टं किम् इति पृष्टे पदं नाम पदमेव शक्तं विद्यते, वाक्यं शक्तं नास्ति, शक्तं पदं। पदसमुदायः वाक्यम्। इदानीं कश्चन किञ्चित् कम्यूनिटी विद्यते। किं तत्र मल्टी मिलियनर् कम्यूनिटी इति वदामः।
मल्टी मिलियनर् कम्यूनिटी इति विद्यते किल तत् तावत् कम्यूनिटी कृते पृथक् धनं विद्यते वा? कम्यूनिटी मध्ये 10 धनिकाः सन्ति, सर्वेपि सर्वेषामपि धनिकानां पृथक् पृथक् धनम् अस्ति, पृथक् पृथक् तद् मिलियन् धनं विद्यते। तेषां मेलनेन लोकव्यवहारः धनवान् समुदायस्य नूतनतया पृथक् एकं धनम् आगतं वा? नास्ति किल। तद्वत् पदसमुदायः वाक्यं, तथा च पचति इति वाक्यं। तेषां मते पचति इति वाक्यं पदं न। किं कारणम् इत्युक्ते पदं नाम किम् इति नैयायिकानां समीपे यदा प्रश्नः, वैयाकरणानां समीपे यदा प्रश्नः, तदानीं ते सुबन्तं तिङन्तं पदम् इति वदन्ति। ते किं वदन्ति? शब्दस्य स्वरूपं विद्यते किल, शब्दस्वरूपं नाम किं? यदि कश्चन शब्दः सुबन्तः स्यात् तर्हि तत् पदं, यदि कश्चन शब्दः तिङन्तः स्यात् तर्हि तत् पदम्। एवं च शब्दस्य स्वरूपं स्वीकृत्य एव पदम् इति वदन्ति। नैयायिकाः किं वदन्ति? तथा स्वरूपं मास्तु। कोऽपि शब्दः, यस्य कस्यापि शब्दस्य यदि यं कमपि अर्थं बोधयितुं शक्तिः विद्यते तर्हि सः शब्दः पदम्। तद्रीत्या वैयाकरणानां रीत्या पश्यतु, रामः इत्यत्र राम ह इति विद्यते। राम इति केवलं प्रातिपदिकं, ह इति विसर्गः केवलं सुप् प्रत्ययः। तर्हि वैयाकरणानां रीत्या राम अपि सुबन्तं नास्ति, सु अपि सुबन्तं नास्ति, राम सु इति मिलित्वा सुबन्तं विद्यते। अतः तत् पदं वैयाकरणानां रीत्या शब्दस्वरूपम् आधारीकृत्य। नैयायिकाः किं वदन्ति? राम इति शब्दः विद्यते किल, आम्, तस्य कोऽपि अर्थः विद्यते वा? विद्यते। तर्हि अर्थं बोधयितुं सामर्थ्यं शक्तिः तत्र विद्यते वा? आम्, तर्हि तत् पदं राम इति पदं। सु इत्युक्ते कर्ता इत्यर्थः वा? तर्हि सु इत्यपि पदं। तर्हि तेषां रीत्या राम इति एकं पदं, सु इति एकं पदं, पदसमुदायः वाक्यम् इत्युक्ते रामसु इति वाक्यं तेषां। वैयाकरणानां मते तावत् एकतिङ् वाक्यम् इति वाक्यस्य लक्षणम्। एकतिङ् वाक्यं सेण्टेन्स् इत्युक्ते तत्र एकं तिङन्तं स्यात्, एकं तिङन्तं स्यात्, अथवा एकस्य तिङन्तस्य प्राधान्यं स्यात्। यदि अनेकानि तिङन्तानि भवेयुः तर्हि एकस्य तिङन्तस्य अर्थस्य प्राधान्यं स्यात्। एकतिङ् वाक्यं कुत्र? पश्य मृगो धावति, पश्य इति एकं तिङन्तं, धावति इति एकं तिङन्तं, परन्तु एतत् मिलित्वा एकमेव वाक्यम् इष्टं। तर्हि एकतिङन्तं नास्ति, द्वितिङन्तम् अस्ति। कथं समाधानम् इति पृष्टे एकस्य तिङन्तस्य प्राधान्यं विद्यते, अन्यस्य तिङन्तस्य तावत् अप्राधान्यं विद्यते। अतः वैयाकरणानां रीत्या इदं वाक्यमेव भवतु। तदनन्तरं पश्यामः। तथा च पचति इति वाक्यं पाके पच इति कृतौ ति इति शक्तम्। एवं च पाकरूप अर्थे तेषां पक्षे तावत् पच् इति धातोः पाकः अर्थः, ति इति प्रत्ययस्य कृतिः अर्थः। तेषां पक्षे तावत् पाकः अन्यः, कृतिः अन्या। कृतिः नाम चेतनः विद्यते किल, चेतने यः व्यापारः विद्यते सः व्यापारः कृतिः अथवा यत्नः इति वक्तव्यः। चेतने वा भवतु अचेतने वा भवतु उभयत्र समानः यदि कश्चन व्यापारः अथवा सर्वत्र विद्यमानः चेतनाचेतनसामान्यः यः कश्चन विद्यते सः व्यापारः इति वक्तव्यः तेषां मते। एवं च पच् धातोः पाकः अर्थः, पाकरूपे अर्थे पच् इति धातुः शक्तः, कृतौ कृतिरूपे अर्थे ति इति प्रत्ययः शक्तः। तयोः समुदायरूपत्वात् पचति इति पदं तेषां पक्षे पचति इति वाक्यं सत्यं।
पाकस्य कृतौ जनकतारूपः यः सम्बन्धः सः स्वस्वार्थाभिधानसमर्थयोः प्रकृतिप्रत्यययोः पौर्वापर्यरूपसमभिव्याहाररूप आकाङ्क्षया लभ्यते। इदानीं पश्यतु, यदि एवं तेषां पक्षे कश्चन इदानीं मया तावत् मल्टी मिलियनर् सोसैटी इति उक्तं, तत्र एकम् उदाहरणं दत्तं। समुदायस्य तावत् पृथक् धनं नास्ति, परन्तु अवयवानां पृथक् पृथक् धनं विद्यते। अवयवानां यत् धनं विद्यते तदेव वास्तविकं। समुदायस्य पृथक् धनं नास्ति इति मया उदाहृतं, परन्तु तर्हि अवयवानाम् अर्थान् आदाय एव समुदायः अर्थवान् भवति इति मया उदाहृतं। भवतु तदानीं वदति ननु तर्हि अयं व्यवहारः समीचीनः नास्ति। कः व्यवहारः? समुदायः धनवान् इति उक्तं किल, सः समीचीनः नास्ति। कथं वक्तव्यं? समुदाये ये अवयवाः सन्ति ते अवयवाः धनवन्तः, समुदायः तावत् निर्धनः इत्येव किल वक्तव्यम्। एतत् कथं वा? परन्तु एवमपि लोके भवति इति तर्हि मम अयम् अभिप्रायः, अवयवे यः धर्मः स एव धर्मः समुदाये अपि स्वीक्रियते वा, अथवा अवयवनिष्ठधर्मापेक्षया भिन्नः कश्चन धर्मः समुदायस्य अस्ति वा न वा? यदि अस्ति तर्हि कस्मात् सः धर्मः आगच्छति? यदि नास्ति तर्हि कथं वा अस्ति इति व्यवहारः। एवं प्रश्नाः भवन्ति। न सामान्यतया वदामि अहं। पश्यतु, तत्र एकैकः अपि पुरुषः पृथक् पृथक् धनवान् अस्ति, पृथक् पृथक् धनवान् अस्ति, परन्तु तत्र उदाहरणं तत्र नास्ति, अन्यत्र वदामि। यदि एकः समुदायः विद्यते, एकैकः अपि यदि पृथक् पृथक् विद्यते, तर्हि परस्परं तयोः मध्ये यदि सम्बन्धः एव नास्ति तर्हि समुदायस्य कश्चन नूतनधर्मः नैव आगच्छति। परन्तु अवयवानां मध्ये यदि परस्परं कश्चन सम्बन्धः भवति तदानीं समुदाये विशिष्टधर्मः भवति। एकम् उदाहरणं यदि वदामि तदानीमेव साधु भवति। लोके सर्वत्र शास्त्रे एवमेव। इदानीं विवाहादिषु हारति इति वदामः। तत्र पश्यतु, पृथक् पृथक् द्वौ अवयवौ। एकः अवयवः तावत् हरिद्राचूर्णः, अन्यः तावत् सुधाखण्डः। हरिद्राचूर्णस्य वर्णः तावत् पीतः, सुधाखण्डस्य वर्णः तावत् श्वेतः। तर्हि अनयोः मेलनेन रक्तवर्णः भवति। रक्तवर्णः एवञ्च समुदाये अनयोः मेलनमेव समुदायः। समुदाये यः धर्मः रक्तवर्णः विद्यते, सः वर्णः सुधाखण्डेपि नास्ति, हरिद्राचूर्णेपि नास्ति। सुधाखण्डे श्वेतवर्णः, हरिद्राचूर्णे तावत् पीतवर्णः। अयं तावत् विलक्षणः रक्तवर्णः। कथं समुदायः तावत् अवयवापेक्षया भिन्नः नास्ति। पक्षद्वयं विद्यते, तत्तत् दृष्टान्तानुरोधेन भवति। समुदायः इति कश्चन नास्ति। अवयवाः यदि पृथक् पृथक् भवन्ति तर्हि समुदायः स्वतः नष्टः भवति। एवञ्च अवयवेषु एव व्याप्तः विद्यते समुदायः। समुदायत्वं विद्यते किल, तत् कुत्र व्याप्तं? सर्वेषु अवयवेषु व्याप्तं विद्यते इति एकः पक्षः।
ननु समुदायः तावत् यद्यपि व्याप्तः तथापि तदपेक्षया भिन्नत्वेन एव अस्माभिः अङ्गीकर्तव्यम्। कुत्र एतद् उदाहरणं स्वीकुरु। रक्तवर्णः कुत्र अस्ति इति पृष्टे अवयवापेक्षया समुदायः कश्चन नास्ति इत्युक्ते अवयवे एव रक्तवर्णः स्यात्, परन्तु अवयवे हरिद्राखण्डेपि रक्तवर्णः नास्ति, सुधाखण्डेपि रक्तवर्णः नास्ति। तर्हि तत्र तादृशदृष्टान्ते किं वक्तव्यं, तत्र समुदायः इति कश्चन अस्माभिः अङ्गीकर्तव्यः। एवञ्च एतयोः द्वयोः अपि मेलनं भवति, मेलनेन कश्चन नूतनः धर्मः, स एव धर्मः कः, रक्तवर्णः, सः तत् समुदायनिष्ठः इति अङ्गीकर्तव्यम्। अवगतं वा? कुत्रचित् न भवति तदपि। तत्र शास्त्रे तत्र नीरक्षीरन्यायः तिलतण्डुलन्यायः इति वदेत्। तत्र तिलतण्डुलन्यायः इति तण्डुलेषु तिलाः सन्ति, बहुवारं यद्यपि मिश्रणं क्रियते तथापि तिलाः पृथगेव दृश्यन्ते, तण्डुलाः पृथगेव दृश्यन्ते। नीरक्षीरन्यायः इत्यत्र तावत् किं भवति इत्युक्ते कुत्र नीरं विद्यते कुत्र क्षीरं विद्यते इति विवेचयितुं न शक्नुमः। एवं वदन्ति शास्त्रकाराः। तत्रापि पश्यतु, तत्र दृष्टान्तः इत्युक्ते दृष्टान्ते विद्यमानं कञ्चन अंशं कञ्चन भागम् आदाय एव तत्र प्रकृतस्य समर्थनं कुर्वन्ति शास्त्रकाराः। संपूर्णतया दृष्टान्तः अत्र न अन्वेति, प्रकृते न अन्वेति, दार्ष्टान्तिके न अन्वेति। पश्यतु, तिलतण्डुलन्याये भेदः नास्ति इति वदति किल। तिलानां भारः तावत् हाफ़् kg विद्यते, तण्डुलानां भारः हाफ़् kg, मिश्रणं क्रियते। दर्शनवेलायां यद्यपि पृथक् पृथक् दृश्यते, वेट् तावत् जास्ति विद्यते किल। तत्र पूर्वमेव अवयवविभागविषये एवञ्च तत्र मिश्रणं न भवति इति यद्यपि उक्तं, तथापि भारः मिश्रितः। तत्र नीरक्षीरे अपि तत्र भारः अपि अधिकः जातः, कुत्र नीरं कुत्र क्षीरम् इति विवेक। एवञ्च किमर्थम् इत्युक्ते बहु उक्तवान् अहम्। इदानीं यत्र समुदाये पृथक् कश्चन धर्मः अस्माभिः अनुभूयते, सः धर्मः कथम् आगतः, कस्मात् इति प्रश्नः। इत्युक्ते तत्र हारति इति वदामः, तत्र विद्यमानः रक्तवर्णः हरिद्रायाः सकाशात् आगतः वा अथवा सुधायाः सकाशात् आगतः वा इति पृष्टे पृथक् पृथक् नास्ति, उभयोः मेलनेन नूतनः आगतः इति वक्तव्यम्। संसर्गमर्यादा इति वदन्ति। एतत् संसर्गमर्यादा। कदाचित् अयं छात्रः अतीव मृदुस्वभावः, अन्यः यज्ञदत्तः अपि मृदुः विद्यते, अयम् अत्र पठति, सः अन्यत्र ग्रामे पठति। यदा विरामकाले उभावपि मिलतः तदानीं महान् शब्दः आगच्छति। कथम् इत्युक्ते तद् ग्रूप् विद्यते किल, संसर्गेन नूतनशक्तिः आगच्छति। छात्राणां मध्ये एवमेव। तद्वत् पदानां पृथक् पृथगेव शक्तिः विद्यते। कुत्र? इदानीं पच् धातोः पाकरूपः अर्थः, ति इति प्रत्ययस्य कृतिः इत्येव अर्थः, तावदेव। परन्तु पचति इति मेलनेन किं भवति, पाकानुकूला कृतिः, पाक अनुकूला कृतिः। तर्हि अनुकूल इति अर्थः विद्यते किल, सः अर्थः कस्मात् आगतः इति पृष्टे तम् अर्थं बोधयितुं पचति इति समुदायस्य शक्तिः विद्यते इति न अङ्गीकुर्वन्ति नैयायिकाः। संसर्गमर्यादैया நீ என்னடா கொடுக்கறதுன்னா, அவங்க ரெண்டு பேர் சிவம்போது புது சக்தி பிறந்துட்டு போ. एवञ्च पचति इति समुदायः विद्यते किल, स एव समुदायः अनुकूलरूप अर्थबोधकः इति न वदन्ति।
पाकानुकूला कृतिः इति आनुकूल्यरूपः अर्थः संसर्गमर्यादया भासते। तद्वदति पाकस्य कृतौ जनकतारूपः यः सम्बन्धः इत्युक्ते पाकजनककृतिः। पचति इत्यत्र पाकजनककृतिमान् इति अर्थः। पाकस्य पच् धात्वर्थस्य कृतौ ति इति प्रत्ययार्थे जनकतारूपः यः सम्बन्धः इत्युक्ते पाकजनकः पाकजनिका कृतिः यः सम्बन्धः सः स्वस्वार्थाभिधानसमर्थयोः। प्रकृतिः स्वार्थमेव अभिदधाति, प्रत्ययः केवलं स्वार्थमेव अभिदधाति। प्रकृतिप्रत्यययोः पौर्वापर्यरूपसमभिव्याहाररूप पौर्वापर्यं प्रकृतिः पूर्वं प्रयोक्तव्या, प्रत्ययः परत्र प्रयोक्तव्यः इति तादृशपौर्वापर्यविशिष्टः यः समभिव्याहारः उच्चारणं पचति इत्युक्ते पाकानुकूला कृतिः इत्यर्थः भवति। शास्त्रेषु कुत्रापि अनुकूलरूपस्य अर्थस्य बोधकः तावत् पदसमुदायः इति नास्ति, वाक्यम् इति नास्ति। वाक्यमेव किल तेषां पक्षे पचति इति वाक्यं। पौर्वापर्यरूपसमभिव्याहाररूप आकाङ्क्षया आकाङ्क्षा एवञ्च पाकः इत्युक्ते मम जनकः कः इति आकाङ्क्षा पाकरूपस्य अर्थस्य भवति। कृतिः इत्यर्थे एवञ्च शब्दात् अर्थज्ञानं बुद्धौ जायते। अर्थविषयकज्ञानं यदा जायते तदानीं पुनः आकाङ्क्षा भवति। मनुष्यस्य स्वभावः एकं ज्ञानं बुद्धौ स्यात्, बुद्धिः एव ज्ञानमेव, एकं ज्ञानम् आत्मनि स्यात्। यदि एकं ज्ञानम् उत्पद्यते तस्मात् ज्ञानात् आकाङ्क्षा भवति, अन्यत् ज्ञानम् उत्पद्यते, तस्मात् ज्ञानात् अन्यत् ज्ञानम्, एवं ज्ञानमेव सर्वत्र, सर्वं ज्ञानमयमेव। अच्छा, एकपदार्थज्ञाने जाते तदर्थान्वित तत्र सः उक्तवान् किल नागेशः। पौर्वापर्यरूपसमभिव्याहाररूप आकाङ्क्षया किं लभ्यते, सम्बन्धः लभ्यते। एवञ्च जनकत्वसम्बन्धावच्छिन्न पाकत्वावच्छिन्न प्रकारतानिरूपित कृतित्वावच्छिन्न विशेषताशाली बोधः पचति इत्यनेन जायते। पचति इत्युक्ते तदानीं बोधः भवति। कीदृशबोधः? पचति इति शब्दः, शब्दात् ज्ञानं भवति, ज्ञाने कश्चन पदार्थः विषयः भवति। एवञ्च सः शब्दः तादृश अर्थविषयकज्ञानं जनयति। शब्दः किं करोति? ज्ञानं जनयति तावदेव। शब्दात् किं भवति? एवञ्च शब्दस्य ज्ञानद्वारा एव अर्थेन साकं सम्बन्धः। साक्षात् पदपदार्थयोः सम्बन्धः किं मूलकः? ज्ञानमूलकः, बोधमूलकः। एवञ्च जनकत्वसम्बन्धावच्छिन्न पाकत्वावच्छिन्न प्रकारता निरूपिता। इदानीं पश्यतु, सामान्यतया अहं वदामि, इत्युक्ते पाकजनिका कृतिः कथं? तावदेव। पचति इत्युक्ते पाकजनिका कृतिः। प्रश्नः, पाकजनिका कृतिः इति अर्थे त्रयः अंशाः। पाकरूपस्य अंशस्य अर्थांशस्य बोधकः पच्, कृतिरूपस्य अर्थांशस्य जनकः ति प्रत्ययः। जनक इति अर्थस्य बोधकः कः इत्युक्ते तत्र एव आकाङ्क्षया जायते इत्युक्तं। तर्हि पचति इत्यस्मात् कः बोधः? पाकजनिका कृतिः इति विद्यते किल। तर्हि पाकजनककृतिविषयकं ज्ञानं पचति इति देवदत्तः वदति। यज्ञदत्तस्य ज्ञानं किं, कीदृशज्ञानं भवति इत्युक्ते
पाकानुकूलकृतिविषयकं ज्ञानं भवति। अनुकूलशब्दः अस्माभिः प्रयुज्यते, तत्र जनकशब्दः प्रयुक्तः ग्रन्थे तावदेव। पाकजनककृतिविषयः बोधः भवति। तर्हि तस्मिन् बोधे कृतिः एव विशेष्यं प्रधानं विद्यते। तत्र तस्मिन् बोधे पाकपदार्थः प्रकारः विद्यते। अयमेव विषयः। यानी ஞானத்தில் நம்ம ஒரு பெரிய விஷயத்தை பார்த்தாலும் கூட புத்தி ஒன்றுத்தை தான் மெயினாக வாங்கும். அந்த மெயின் விசேஷ்யம். அதை ஒட்டி வாங்கிறதெல்லாம் பிரகாரங்கள் இல்லையா? ஒரு பெரிய ஒரு இது யாரோ ஒருத்தர் பாட்டு பாடின்னு ஒருத்தன் வரான்போ, யாரோ ரஜினிகாந்த் பாட்டி பண்ணி வரானா, பின்னாடி 100 பேர் இருக்கானா, மூளை ஃபஸ்ட்டு அந்த ரஜினிகாந்தை மட்டும்தான் வாங்கிக்கும். அவன் பின்னாடி நிறைய பேர் சுற்றின்னு இருக்கா, அது ஒரு பெரிய கார்டன். அதெல்லாம் பிரகாரமாக புத்தியில் தெரியும். அப்போ ஒன்று மெயினாக இருக்கும், பாக்கி. அப்போ தத்வத் ஜனகத்துவ சம்பந்தாவச்சின்ன பாகத்வாவச்சின்ன पाकत्वावच्छिन्न प्रकारता निरूपित कृतित्वावच्छिन्न विशेष्यताशाली जनकत्व संबंधावच्छिन्न इत्युक्ते पाकपदार्थस्य कृतिपदार्थेन कः सम्बन्धः? जन्यजनकभावः सम्बन्धः। एवञ्च स्वजनकत्वं कुत्र विद्यते? स्वनिरूपितजनकत्वं कुत्र विद्यते? कृतौ विद्यते। स्व इति पाकः, स्वनिरूपित तन्निष्ठ जन्यता निरूपित जनकत्वस्य आश्रयः तावत् कृतिः। एवञ्च तदेव जनकत्वमेव सम्बन्धः इति निर्दिशति। जनकत्वसम्बन्धावच्छिन्नः कः? पाकः। तत्र किं विद्यते? पाकत्वं विद्यते। एवञ्च तादृशपाकत्वावच्छिन्नः कः? पाकः। तादृश पाकत्वावच्छिन्न प्रकारता। एवञ्च पाकत्वावच्छिन्नः यः पाकः सः प्रकारः। एवञ्च तत्र किं विद्यते? प्रकारता विद्यते। तादृशप्रकारता निरूपिता किं भवति? प्रकारिता नाम विशेष्यता एव किल? प्रकारता निरूपिता का? विशेषता। तदेव प्रकारिता इति त्वया उच्यते। प्रकारिता इत्युक्ते प्रकारी ज्ञानं भवति, ज्ञाने विशेष्यः अंशः भवति। प्रकारता निरूपिता प्रकारता, तर्हि प्रकारता निरूपित विशेष्यता इत्येव। प्रकारता निरूपित विशेष्यता। तत्र विशेष्यं किम् इत्युक्ते कृतिः। कृतौ किं विद्यते? विशेष्यता। तच्च विशेष्यं कथं विद्यते इति पृष्टे तत् कृतित्वावच्छिन्ना प्रकारता निरूपिता या विशेष्यता सा कथं विद्यते? कृतित्वावच्छिन्ना। कृतित्वावच्छिन्न विशेष्यताशाली बोधः भवति। बोधः कस्मात्? पचति इत्यनेन जायते। तत्र प्रकृतिप्रत्ययार्थयोः सम्बन्धभानप्रयोजिका प्रकृतिप्रत्यययोः समभिव्याहाररूपा आकाङ्क्षा एव। तर्हि पचति इति समुदायस्य केचन किं वदेयुः? पच् धातोः पृथक् तावत् समुदायाद् एव अयं रक्तवर्णः आगतः। समुदायः नास्ति। परस्परं यदा आकाङ्क्षा हरिद्राखण्डस्य सुधाखण्डस्य च तदानीं रक्तवर्णः पुनः भवति। मेलनम् इति वदामः, अत्र समभिव्याहारः इति वदन्ति। एवञ्च तत्र किं जनकत्वरूपसम्बन्धः तावत् कथं भवति? आकाङ्क्षया एव भवति। पृथक् समुदायस्य शक्तिः न अङ्गीक्रियताम्। अवगतं वा? அதனால் குரூப்புன்னு ஒன்று தேவை, அசோசியேஷன் ஒன்று வேஸ்ட்டுன்னு சொல்கிற மதம் அசோசியேஷன்னால ஒன்றும் சாதிக்க தேவையில்லை, தனியாக ஒன்றும் தேவையில்லைன்றது. तत्र प्रकृति प्रत्ययार्थयोः सम्बन्धभानप्रयोजिका प्रकृत्यर्थस्य प्रत्ययार्थस्य च यः परस्परं सम्बन्धः तादृशसम्बन्धविषयकज्ञानं प्रति प्रयोजकः कः इति पृष्टे आकाङ्क्षा एव।
एवञ्च आकाङ्क्षा एव प्रयोजिका अवगतम् सम्बन्धभानप्रयोजिका का इति पृष्टे आकाङ्क्षा एव सा च आकाङ्क्षा किं रूपा प्रकृतिप्रत्यययोः समभिव्याहाररूपा प्रकृतिप्रत्ययोः कथं समभिव्याहारः पौर्वापर्य समभिव्याहारश्च पौर्वापर्यविशिष्टसमभिव्याहारः यथा कथञ्चित् न प्रकृतिः पूर्वमेव प्रयोक्तव्या प्रत्ययः परत्र एव प्रयोक्तव्यः इत्येवम् एवं घटम् इत्यत्र घटस्य आधेयतासम्बन्धेन अर्थकर्मतायाम् अन्वयेन आधेयत्वसम्बन्धावच्छिन्न घटत्वावच्छिन्न प्रकारतानिरूपितकर्मत्वावच्छिन्न विशेष्यताकबोधेऽपि सम्बन्धभानप्रयोजिका घटपदाव्यवहितोत्तरत्वविशिष्ट अम्पदत्वरूप आकाङ्क्षा एव तत्रापि समुदायः नास्ति घट तत्र किं वदन्ति घट इति प्रकृतिः अम् इति प्रत्ययः तत्र किं घटम् इत्यत्र तत्र कर्मत्वं विद्यते किल कर्मत्वस्य आधारः कः इत्युक्ते घटः तत्र कर्मत्वं तावत् आधेयं विद्यते एवञ्च घटम् इत्यत्र वयं किं वदामः अस्माकं भाषा घटनिष्ठकर्मत्वम् इति वदामः वयं घटनिष्ठकर्मत्वम् अपि इति वदामः घटनिष्ठकर्मत्वम् इत्युक्ते घटः एव आधारः निष्ठः इति कः उच्यते कर्मत्वम् उच्यते तर्हि कर्मत्वमेव आधेयम् इति ज्ञायते तर्हि घटम् इत्यत्र परस्परं घटपदार्थस्य कर्मत्वस्य च आधाराधेयरूपः सम्बन्धः विद्यते विद्यते किल आधारस्य आधेयस्य च मध्ये विद्यमानसम्बन्धः तदानीमेव अस्माकं बोधः कथं भवति घटनिष्ठकर्मत्वम् इति स्यात् अन्यथा कथं स्यात् घटकर्मत्वम् इति पृथक् पृथक् तिलतण्डुलन्यायः यथा उच्यते तद्वत् मिश्रणमेव न भवति परन्तु अस्माकं ज्ञानं कथं भवति मिश्रितत्वेन एव ज्ञानं भवति मिश्रितत्वेन ज्ञानम् इत्युक्ते घटनिष्ठकर्मत्वं तर्हि प्रश्नः निष्ठ इति वदति किल निष्ठ इत्युक्ते घटपदार्थस्य कर्मपदार्थेन साकम् आधेयतासम्बन्धः कर्मत्वेन साकं द्वितीयायाः यः अर्थः कर्मत्वं तेन कर्मत्वेन साकं न्यायमते एवं तेन कर्मत्वेन साकं घटपदार्थस्य तावत् इत्युक्ते आधेयता यत्र आधेयता एवञ्च आधेयता इति यः सम्बन्धः तादृशसम्बन्धबोधकः शब्दः तत्र कः कोऽपि शब्दः नास्ति घटम् इत्येव तर्हि तत्र घटम् इति यः समुदायः समुदायस्य शक्तिः इति स्वीक्रियते वा न इति वदति कथम् इत्युक्ते यदा वा परस्परं प्रकृतिप्रत्ययोः एवं रीत्या समभिव्याहारः तेन समभिव्याहारेण आकाङ्क्षावशात् भवति एवञ्च இந்த கிரெடிட்டை அவனுக்கு கொடுக்காதான்றான் வேறு ஒன்றும் இல்லை இந்த கிரெடிட் இருக்குது பாரு தாதிருஷ அர்த்த போதன சாமர்த்தியம் சமுதாயே வித்தியதே இது மாஸ்து அந்த சப்தஸ்வரூபத்தை விட்டுறான் அவன் ஏன்டா நாம் ரெண்டு பேர் ஒருத்தன் கொடுத்துக்கலாம் அப்படின்றான் சரியா வீட்டுக்காரனும் வாடகைக்காரனும் சேர்ந்துருவானுங்க கடைசியில் அவங்க இவனை விட்டுருவான் தரகரை விட்டுருவான் இவன் ரெண்டு பேரும் ஃப்ரெண்ட்ஸ் ஆகிடுவான் பணத்தை வந்து இவங்க ரெண்டு பேரும் ஒருத்தர் கொடுத்துருப்பாங்க தரகரை கொடுக்க மாட்டான் சரியா வாடகை வாக்கும்போது வாஸ்தவத்தில் தரகரை பொறுத்து கொடுத்தானா அந்த தரகருக்கு ஓனரும் கொடுக்கணும் யார் ரெண்டுக்கு வந்திருக்கானோ இவனும் கொடுக்கணும் ஒரு மாதம் வாடகை கொடுக்கணும் அவனுக்கு 2 வாடகை வந்துடும் அவன்கிட்டேருந்து இங்கே வீடு இருக்குன்னு லைட்டாக தெரிஞ்சுன்ட்டு அவனை விட்டுட்டு இவா 2 பேர் சம்மந்தப்பட்டுருவான் அது எதுக்கு சார் அவனுக்கு கொடுக்கணும் இப்போ அவனுக்கு கொடுத்தா நீங்களே 20,000 நானும் 20,000 40,000 போகிறோம் இப்போ நீங்கள் என்ன பண்ணோம் 10,000 கொடுங்க போதுன்னுவோம் உங்கள் 2 பேர் பேச முடிச்சுருவோம் உனக்கு லாபம் எனக்கு லாபம் இது மாதிரி அந்த கிரெடிட்டு சப்தத்துக்கு கொடுக்க வேண்டாமே ஆகாங்ஷாவசாத் கிடைக்க தான் போதும் நிச்சயமாக நிஷ்ட இது தாதிருஷ அர்த்த பிராப்தி கேன பவத்தின்ற கேள்வி நிச்சயமாக வரும் அந்த பத சமுதாயத்தினால வந்துடுத்து வாக்கியத்தினால வந்துடுத்துன்னு ஒத்துக்க வேண்டாம் இவாளுக்குள்ளே பேசி முடிச்சிட்டான்னு ஒத்துக்கோன்றான் அது மாதிரி கொண்டு ஆமாம் ஏன்டா அது ஒத்துக்கலாமே அந்த ஏன் ஆகாங்ஷானால கிடக்குன்னு போது அது எதுக்குன்னு சொல்ல போகிறான்
एवं घटम् इत्यत्र घटस्य आधेयतासम्बन्धेन अमर्थकर्मतायां अप्रत्ययार्थ कर्मतायाम् अन्वयः भवति इति वदति। तेन हेतुना आधेयत्वसम्बन्धावच्छिन्न घटत्वावच्छिन्न प्रकारता तत्सतं कथम् इत्युक्ते तत्र आधेयत्वसम्बन्धः इत्युक्ते तत्र घट इति प्रातिपदिकस्य यः अर्थः घटपदार्थः तस्य अम् इति प्रत्ययस्य अर्थः यः यत् कर्मत्वं तेन साकम् आधेयतासम्बन्धः इत्युक्ते स्वनिष्ठ आधारत्वनिरूपित आधेयता कुत्र विद्यते कर्मत्वे विद्यते। एवञ्च तदेव आधेयतासम्बन्धः। एवञ्च आधेयता घटस्य आधेयतासम्बन्धेन अमर्थकर्मतायाम् अन्वयेन आधेयत्वसम्बन्धावच्छिन्न आधेयत्वम् इति यः सम्बन्धः तादृशसम्बन्धेन अवच्छिन्नः विद्यते घटपदार्थः। एवञ्च अवच्छिन्नः इत्युक्ते विशिष्टः इति। कथं तस्य विशिष्टं स्वनिष्ठ आधारत्वनिरूपितं यत् आधेयत्वं तस्य आधेयत्वस्य तावत् अनुयोगी विद्यते तत् कर्मत्वम् अनुयोगी विद्यते तत् कर्मत्वं तदेव सम्बन्धः। एवञ्च आधेयत्वसम्बन्धावच्छिन्नः कः घटपदार्थः। सम्बन्धावच्छिन्नः घट एव सम्बन्धावच्छिन्न घटत्व तादृश सम्बन्धावच्छिन्न घटपदार्थनिष्ठ घटत्वावच्छिन्ना या प्रकारता घटत्वावच्छिन्न प्रकारता इत्युक्ते ज्ञानं विद्यते। ज्ञाने तावत् एकः अंशः प्रकारः विद्यते अन्यः अंशः विशेष्यं विद्यते। एवञ्च यः अंशः प्रकारः इति उच्यते तस्मिन् अर्थे तावत् प्रकारता विद्यते। एवञ्च प्रकारता प्रकृते प्रकारता कुत्र विद्यते इत्युक्ते घटपदार्थः एव प्रकारः। घटपदार्थे प्रकारता विद्यते। एवञ्च घटत्वावच्छिन्नः कः घटः। घटत्वावच्छिन्न प्रकारता तादृश घटप्रकारता इत्युक्ते घटनिष्ठप्रकारता इति वक्तव्यं। तदेव किल तथा किल घटनिष्ठप्रकारता निरूपिता तादृशप्रकारता निरूपितं किम् इत्युक्ते अम्पदार्थः कः कर्मत्वम्। एवञ्च कर्मतात्वावच्छिन्न एवञ्च कर्मत्वत्वावच्छिन्न कर्मत्वत्वम् इत्युक्ते कर्मतात्वम् इति वदति। एवञ्च अम् इत्यस्य कर्मतार्थः तत्र कर्मत्वं विद्यते कर्मतात्वं विद्यते। एवञ्च प्रकारतानिरूपित कर्मतात्वावच्छिन्नः कर्मतात्वावच्छिन्नं किम् इत्युक्ते विशेष्यं कर्म तदेव सत्यं कर्मतात्वावच्छिन्नं किम् इत्युक्ते कर्मता। एवञ्च तादृशकर्मता एव किं विद्यते विशेष्यं विद्यते। कर्मतारूप विशेषनिष्ठा का विद्यते विशेष्यता विद्यते। तादृशविशेष्यता कः विद्यते सः बोधः विद्यते ज्ञानं विद्यते। बोधेपि भवतु। एवञ्च अस्मिन् बोधे सम्बन्धरूपस्य अर्थस्य प्रतिपादकः कः इति पृष्टे सम्बन्धभानप्रयोजिका का इति पृष्टे घटपद अव्यवहितोत्तरत्वविशिष्ट अम्पदत्वरूप आकाङ्क्षा एव। एवञ्च अस्माकं व्यवहारः प्रथमं प्रकृतिः तदनन्तरं यदि प्रत्ययः प्रयुज्यते तदानीम् आकाङ्क्षावशात् किं भवति तयोः परस्परम् एवं रूपेण सम्बन्धः भवति। सम्बन्धरूपस्य अर्थस्य बोधकः अन्यः कश्चन नापेक्ष्यते। अन्यथा घटः कर्मत्वम् आनयनं कृतिः इति
पदसमुदायेनापि आधेयत्वसम्बन्धावच्छिन्न घटत्वावच्छिन्न प्रकारतानिरूपित कर्मत्वत्वावच्छिन्न विशेषताकः निरूपकत्वसम्बन्धावच्छिन्न कर्मत्वावच्छिन्न प्रकारतानिरूपित आनयनत्वावच्छिन्न विशेषताकः अनुकूलत्वसम्बन्धावच्छिन्न आनयनत्वावच्छिन्न प्रकारतानिरूपित कृतित्वावच्छिन्न विशेषतानिरूपकः बोधः स्यात् अन्यथा बोधः स्यात्। घटः इत्युक्ते घटम् इति न वदति। घटः कर्मत्वम् आनयनं कृतिः इत्युक्ते अपि घटम् आनय इति वाक्यात् यः बोधः भवति सः बोधः घटः कर्मत्वम् आनयनं कृतिः इत्युक्ते अपि भवति। भवति वा? न भवति। कदा भवति? घट आनी तदनन्तरं तावत् सिप् इत्येवं प्रयुक्ते एव अथवा आनय इत्येवं प्रयुक्ते एव एतादृशबोधः भवति। एवञ्च आकाङ्क्षया भवति। एतादृश आकाङ्क्षया एव एतादृश अर्थः भवति इति स्वीकारे कृते एव घटः कर्मत्वम् आनयनं कृतिः इति अस्मात् ஏதாதச ஞானம் ந ஸ்யாத் அன்யதா. இப்படி சொன்னாலும் வந்துடும். குடம் ஆப்ஜெக்டு, ஆனயனம் ஆக்ஷன் அப்படின்னு சொன்னாலேயே குடத்தை கொண்டு வான்ற அர்த்த ஞானம் வந்துடும். அப்படி வர்றதில் வரக்கூடாது. அது வேற ஒன்று. ஒருவேளை அவனுக்கு அது மாதிரி விற்பத்தி வந்தால் வரலாமேன்னு கேள்வி விடமாட்டாய்வா. அவன் வந்து விபரீத விற்பத்தி, அவன் அப்படி பழகிட்டான்டா. எங்கே வருதுன்னு இப்போ வந்து குடத்தை கொண்டு வா அப்படின்னா ஒரு குக்கா குடா குமு குக்கா இப்படி ஒரு பேசுவா. எல்லாத்துக்கும் கூ குடம் கொண்டு வா அப்படின்னா குக்கா குடா கும். இது மாதிரி உனக்கு சக்தி கிரகம் இருந்ததுன்னா வந்துட்டு போட்டோமே அப்படின்னு வேறு இடத்துல கேட்க போகிறாது. இது நிறுத்திக்கலாமா? அதோட அப்படி உற்பத்தினா வந்துட்டு போட்டோமேன்றார். இங்கே தான் ஒரு சாஸ்திரக்காரில் வராதுன்னு வந்தால் உனக்கு என்னடா அப்படின்வா. இங்கே தான் வித்தியாசம். சரி போகலாமா? சரி.